அனைவருக்கும் வணக்கம். நான் கோவையிலிருந்து ரேவதி மோகன் ஆச்சாரியா. இப்போது நாம் ஸ்ரீ ராம சகஸ்ரநாம ஸ்தோத்திரம் கேட்போம். ஸ்ரீ கணேசாய நமः. न्यासः अस्य श्रीरामसहस्रनाममाला मन्त्रस्य विनायकऋषिः अनुष्टुप् छन्दः श्रीरामो देवता महाविष्णुरिति बीजं गुणबृन्निर्गुणो महानिति शक्तिः सच्चिदानन्दविग्रह इति कीलकं श्रीरामप्रीत्यर्थे जपे विनियोगः. ध्यानं ध्यायेदाजानुबाहुं धृतदशरथनुषं बद्धपद्मासनस्थं पेतं वासोवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्गारूढ सीतामुखकमलमिलल्लोचनं नीरदापं नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रम् नीलाम्बोधरकान्तिकान्तमनिशं वीरासनाध्यासिनं मुद्रां ज्ञानमयीं ददानमपरं हस्ताम्बुजं जानुनी सीतां पार्श्वगतां सरोरुहकरां विद्युन्निभां राघवं पश्यन्तीं मुकुटाङ्गदादि विविधा कल्पोज्ज्वलाङ्गं भजे. ॐ राजीवलोचन श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्तैकप्रयोजनः विश्वामित्रप्रियो दान्तः शत्रुजित् शत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः ज्ञानभाव्योपरिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः करध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिवृडो दृढः ईशः खड्गधरः श्रीमान् कौशलेयो नसूयकः विपुलांसो महोरस्कः परमेष्टिपरायणः सत्यव्रतः सत्यसन्धो गुरुप्रमदार्मिकः लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यो जितमायो रघुत्वहः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरपीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः कविः सुग्रीववरदः सर्वपुण्यादिकप्रदः भव्यो जितारिषड्वर्गो महोदरोकनाशनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषश्चतुर्बाहुः सर्वावासो दुरासदः स्मितभाषी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः धीरो धान्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रजः सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी यज्ञेशो
जरामरणवर्जितः वर्णाश्रमकरो वर्णी शत्रुजित्पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः भूतो दुर्ज्ञेयः पूर्णः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः विनीतात्मा वीतरागस्तपस्वी जनेश्वरः कल्याणप्रकृतिकल्पः सर्वेशः सर्वकामदः अक्षयपुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः ब्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः संसारोद्धारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वकृत् नित्यो नियतकल्याणः सीताशोकविनाशकृत् काकुत्स्थपुण्डरीकाक्षो विश्वामित्रभयापहः मारीचदमनो रामो विराधवदपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत् स्वामी कालज्ञानी महापटुः अनिर्विण्णो गुणग्राही निष्कळङ्कः कळङ्कः स्वभावभद्रः शत्रुघ्नः केशवस्थाणुरीश्वरः भूतादिशम्भुरादित्यस्तविष्टः शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गी भक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वजित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपाः लोकाध्यक्षो महाबाहुरमृतो वेदवित्तमः सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्र ऊर्जितभ्रांशुर् उपेन्द्रो वामनो बली धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः जानकीवल्लभः पूज्यः प्रकटप्रीतिवर्धनः सम्भवोतीन्द्रियो वेद्यो निर्देशो जाम्भवत्प्रभुः मदनो मतनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणी साधुर्जटायुप्रीतिवर्धनः नैकरूपो जगन्नाथः
सुरकार्यहितस्वभूः जितक्रोधो जितारादिप्लवकादिपराज्यदः वसुदः सुभुजो नैकमायो भव्यप्रमोदनः चण्डांशुः सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो दुर्यो व्यक्ताव्यक्तस्वरूपदृक् वसिष्ठो ग्रामणी श्रीमान् अनुकूलप्रियं वदः अतुलः सात्विको धीरः शरासनविशारदः ज्येष्ठः सर्वगुणो वेतः शक्तिमांस्ताडकान्तकः वैकुण्ठप्राणिनां प्राणः कमटः कमलापतिः गोवर्धनधरो मत्स्य रूपः कारुण्यसागरः कुम्भकर्णप्रभेता च गोपिगोपालसंवृतः मायावी व्यापको व्यापी रैणुकेयबलापहः पिनाकमतनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरदाग्रजः श्रीधरः सद्गतिर्लोकसाक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णपुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोदरोदराधारश्चतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गप्रजागरः लोकगर्भशेषशायी क्षीराब्धिनिलयोमलः आत्मयोनिरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भो निवृत्तविषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय सगतिः कृती पर्जन्यः कुमुदो भूता वासः कमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारीमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्तकृत् दिव्यायुधधरः श्रीमान् अप्रमेयो जितेन्द्रियः भूदेववन्द्यो जनकप्रियकृत् प्रपितामहः उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः सुवृतः सुलभः सूक्ष्मः सुघोषः सुखदः सुधीः दामोदरोच्युतः शार्ङ्गी वामनो मधुराधिपः देवकीनन्दनः शौरिः शूरः कैटभमर्दनः सप्तताळप्रभोक्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सर ऋतुः पक्षो ह्ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो
रसात्मकः सर्वदुःखातिगो विद्या राशिः परमगोचरः शेषो विशेषो विगत कल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वर्ण्यो वर्ण्यगुणोज्ज्वलः कर्मसाक्ष्यमरश्रेष्ठो देवदेवः सुखप्रदः देवादिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्री शार्ङ्गपाणिरघूत्तमः मनोबुद्ध्यहङ्कारप्रकृतिर्पुरुषो व्ययः अहल्यापावनस्वामी पितृभक्तो वरप्रदः न्यायो न्यायी नयी श्रीमान् नयो नगदरो ध्रुवः लक्ष्मी विश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः वाणारिमर्दनो यज्वान् उत्तमो मुनिसेवितः देवाग्रणेः शिवाध्यान तत्परः परमः सामगेयप्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यपुण्यादिकः पूर्वः पूर्णः पूरयिता रविः जटिलः कल्मषध्वान्त प्रभञ्जनविभावसुः अव्यक्तलक्षणो व्यक्तो दशास्यद्विभकेसरी कलानिधिः कलानाथो कमलानन्दवर्धनः जयी जितारिः सर्वादिश शमनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः आशुशब्दपतिः शब्दा गोचरो रञ्जनो रघुः निःशब्दप्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्वः सहस्रपात् सनातनतमश्रग्वी पेशलोजविनाम्बरः शक्तिमान् शङ्खबृन्नाथः गदापद्मरताङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वीतसाध्वसः शताननः सहस्राक्षः शतमूर्तिर्गणप्रभः हृत्पुण्डरीकशयनः कठिनो द्रवयेव च उग्रो ग्रहपतिः श्रीमान् समर्थो नर्तनाशनः अधर्मशत्रुरक्षोज्ञः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजातरः श्रीमान् भवानी प्रियकृद्वशी नरो नारायणश्यामः कपर्दी नीललोहितः रुद्रः पशुपतिस्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिश्वा विरिञ्जो विष्टरश्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालकिल्यो महाकल्पः कल्पवृक्षः कलाधरः निदागस्तपनो मेघश् लक्षणः परपलापहृत् कबन्धमदनो दिव्यः कम्बुग्रीवशिवप्रियः शङ्गो नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोऽतिथिशोरः प्रमादी पापनाशकृत् वसुश्रवाः कव्यवाहः
प्रदप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्दो महाद्युतिः पवित्रपादपापारिर्मणिपूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्दर्शो दुस्सहो भयः अमृतेशोऽमृतवपुर्धर्मी धर्मः कृपाकरः भर्गो विवश्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः नक्षत्रमाली नागेशः स्वादिष्ठानशटाश्रयः चतुर्वर्गबलो वर्णि शक्तित्रयबलं निधिः निदानगर्भो निर्व्याजो गिरीशो व्याळमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जयः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्तः कालज्ञानी महावटुः परार्थवृत्तिरचलो विविक्तश्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वेद्यो वैद्यो वेद्गोप्ता सर्वामरमुनीश्वरः सुरेन्द्रकरणं कर्म कर्मकृत् कर्म्यतोक्षजः ध्येयो दुर्योधराधीशः सङ्कल्पः शर्वरीपतिः परमार्थगुरुर्वृद्धः शुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्वन्द्यो यज्ञेशो यज्ञपालकः प्रभविष्णुर्ग्रहिष्णुश्च लोकात्मा लोकभावनः केशवः केशिः काव्यः कविः कारणकारणं कालकर्ता कालशेषो वासुदेवः पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरोहंसो विश्वक्सेनो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वैकुण्ठपुण्डरीकाक्षः कृष्णः सूर्यः सुरार्चितः नारसिंहो महाभीमो वक्रदंष्ट्रो नखायुधः आदिदेवो जगत्कर्ता योगेशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो धाता दामोदरप्रभुः त्रिविक्रमस्त्रिलोकेशो ब्रह्मेश प्रीतिवर्धनः वामनो दुष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्यकीर्तेर्धृतिस्मृतिः कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दरात्रिनिकेतनः बदरीनिलयः शान्तस्तपस्वी वैद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः श्रियपतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणज्ञः पुण्यदः प्रीतिवर्धनः शङ्की चक्री गदे शार्ङ्गी लाङ्गली मुसली हली
किरीटी कुण्डलीहारी मेखली कवचीध्वजी योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः शास्त्राशास्त्रकरः शास्त्रं शङ्करः शङ्करस्तुतः सारथिः सात्विकः स्वामी सामवेदप्रियः समः पवनः संहतः शक्तिः सम्पूर्णाङ्गः समृद्धिमान् स्वर्गतः कामदः श्रीदः कीर्तिदो कीर्तिनाशनः मोक्षदः पुण्डरीकाक्षः क्षीराब्धि कृतकेतनः सर्वात्मा सर्वलोकेश प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकृद्देवः सर्वलोकसुखावहः अक्षय्यः शाश्वतोऽनन्दः क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्तास्यो मितभाषणः आजानुबाहुः सुमुखः सिंहस्कन्दो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजः सुदीप्तिमान् कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वसृङ् विश्वगोप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमानाश्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्तमसः चेता नारायणः परः अनादिनिधनस्रष्टा प्रजापतिपतिर्हरिः नारसिंहो हृषीकेशः सर्वात्मा सर्वदृक्वशी जगदस्ततुतश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरेश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वदृग्व्ययः पुराणपुरुषस्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम परागाश परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतस्थाणुर् उग्रः साक्षी प्रजापतिः हिरण्यगर्भः शविता लोकगृल्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारवाच्यो भगवान् श्रीर्भूलीलापतिः पुमान् सर्वलोकेश्वर श्रीमान् सर्वज्ञः सर्वतोमुखः
स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिकसुहृत्सुखी कृपापीयूषजलधिः शरण्यः सर्वदेहिनां श्रीमान्नारायणस्वामी जगतां पतिरीश्वरः शेषः शरण्यो भूतानां संश्रिताभीष्टदायकः अनन्तश्रीपतिरामो गुणभृन्निर्गुणो महान् फलश्रुतिः इदं सहस्रं रामस्य नाम्नां मुक्तिप्रदायकं सर्वसिद्धिकरं पुण्यं सर्वपापविनाशनं यः पठेत् पाठयेत् वापि रामनामसहस्रकं सर्वपापविनिर्मुक्तो लोभक्रोधविवर्जितः इदं स्तोत्रं महत्पुण्यं देवानामपि दुर्लभं सर्वसिद्धिकरं पुण्यं सर्वमङ्गलदायकम् इति श्री आनन्दरामायणे वाल्मीक्ये श्रीरामसहस्रनामस्तोत्रं सम्पूर्णम् अपराधमन्त्रं यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव रामचन्द्र नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व रघुनन्दन अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष पुरुषोत्तम शुभं शुभं शुभम्